ॐ गुरुभ्यो नमः हरिः ओं गुरुब्रह्म गुरुविष्णो गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्मा तस्मै श्रीगुरवे नमः वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वतः <coughs> ॐ नमो भगवते सर्वमङ्गलदायिनि सर्वयन्त्रस्वरूपिणि सर्वमन्दिरस्वरूपिणि सर्वलोकजननि सर्वाभीष्टप्रदायिनि सर्वा महातिरिपुरसुन्दरी महादेवी सर्वापीष्टमसातय सातय आपेतो नासयनासय नासय सन्दोप्राभ्य प्राप्य सहकुटुम्बं वर्धय वर्धय पाहि मां दुभ्यं नमः पाहि मां दुभ्यं नमः पाहि मां दुभ्यं नमः पाहि मां दुभ्यं नमः ॐ नमो भगवति सर्वमङ्गलदायिनी सर्व सर्वयन्त्रस्वरूपिणि सर्वमन्दिरस्वरूपिणि सर्वलोकजननी सर्वाभीष्टप्रदायिनि महातिरिपुरसुन्दरीमहादेवी शर्वाभीष्टमसादय साधय आपेदाय नासय नासय सम्भद्रोऽप्राय प्राभ्य सहकुटुम्बं वर्धय वर्धय पाहि मां दुभ्यं नमः पाहि मां श्रीदेवि दुभ्यं नमः पाहि मां देवि श्रीदेवि दुभ्यं नमः पाहि मां श्रीदेवि दुभ्यं नमः ॐ नमो भगवति सर्वमङ्गलदायिनी सर्व्यन्त्रस्वरूपिणि सर्वमन्दिरस्वरूपिणि सर्वलोकजननि सर्वाभीष्टप्रदायिनि महातिरिपुरसुन्दरी महादेवी सर्वाभीष्टमसादय सादय आपोदय नाशय नासय संवत्रोप्राय प्राप सहकुटुम्बं वर्धय वर्धय पाहि मां श्रीदेविदुभ्यं नमः पाहि मां दुभ्यं नमः पाहि मां दुभ्यं नमः पाहि मां दुभ्यं नमः ॐ नमो भगवते सर्वमङ्गलतायिनि सर्व्यन्त्रस्वरूपिणि सर्वमन्त्रस्वरूपिणि सर्वलोकजननि सर्वाभीष्टप्रदायिनि महातिरिपुरसुन्दनि महादेवी सर्वाभीष्टमसादय सादय आपोदो नासय नासय सम्बोधोप्रा प्राभ्य प्राभ्यं सहकुटुम्बं वर्धय वर्धय पाहिमांसि देवि दुभ्यं नमः पाहिमांसि देवि दुभ्यं नमः पाहिमांसि देवि दुभ्यं नमः हरिः ओं सर्वमङ्गलमङ्गल्ये शिवे सर्वातसाधके सरणेत्र्यम्बके गौरीमहालक्ष्मि नमोऽस्तु ते